ओम श्री कृष्ण परमात्मने नमः। श्रीमद्भगवद्गीता अथ नवमोऽध्यायः। राजविद्या राजगुह्य योगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यजज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्य योगः भरतमिदमुत्तमम् अत्यक्षावगमनन्दनं श्रीगं गत्वमय अक्षद्धाभूषादन्नस्य सपरन्तवा अप्याप्याम्यां निबध्यन्ते भूतसंसारवर्तमनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः। नस्तमस्तानि भूतानि पश्चिमेकमेश्वरं भूतभुवनबुद्ध भूतं बुद्धनभूतस्थो ममात्मा भूतभावनः। यदाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं निंसिता क्षये कल्पक्षये पुनस्तानि कल्पगौरवजान्यहम् प्रकृतिं स्वाममस्तभ्य विसृजामि पुनः पुनः। भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वसात्। न च मन्तानि कर्माणि कुर्वन् सिद्धिनवाप्यसि। मायरि कावली प्रति संवत्सरं कृष्णाष्टमी फोटोस् మాయని బాధని పిల్ల గ్రోడిన రాగము చేయమని ఎవరిని ఎవరితోటి ముడి పెడుతూని ఆట చివరికి ప్రతి